प्रियमित्राणि, नमो नमः। संस्कृतभारत्या आयोज्यमानायां शिबिरोत्तरशिक्षणमालिकायां विभक्तिवल्लरी इत्येतस्य पुस्तकस्य अभ्यासं वयं कुर्वन्तः स्मः। एतावता अन्यासां विभक्तीनाम् अभ्यासः जातः। अद्य वयं सप्तमीविभक्तेः अभ्यासं कुर्मः। सप्तमीविभक्तिः कुत्र भवति इति चेत् सर्वेषामपि वस्तूनां कोऽपि आधारः भवति एव। एवं यः आधारः भवति तस्य सप्तमीविभक्तिः भवति। उदाहरणं, मम गृहे एकः शुनकः अस्ति। गृहं शुनकस्य आधारः अस्ति, अतः गृहे इति सप्तमीविभक्तेः रूपं प्रयुक्तम् अस्ति। अभ्यासः। अधः सूचितान् आधारभूतान् शब्दान् आश्रित्य वाक्यानि रचयत। के शब्दाः सन्ति इति प्रथमं पश्यामः। बेङ्गलूरुनगरं, जयनगरम्, उद्यानं, सस्यं, फलं, बीजानि। इदानीं क्रमशः अभ्यासं कुर्मः। बेङ्गलूरुनगरं, जयनगरं। बेङ्गलूरुनगरे जयनगरम् अस्ति। जयनगरम् उद्यानं। जयनगरे उद्यानम् अस्ति। उद्यानं सस्यम्। उद्याने सस्यम् अस्ति। सस्यं फलं। सस्ये फलम् अस्ति। फलं बीजानि। फले बीजानि सन्ति। पुनः अन्ये शब्दाः। विद्यालयः, प्रकोष्ठः, ग्रन्थालयः, ग्रन्थः, नीतिविषयाः। विद्यालयः प्रकोष्ठः। विद्यालये प्रकोष्ठः अस्ति। प्रकोष्ठः ग्रन्थालयः। प्रकोष्ठे ग्रन्थालयः अस्ति। ग्रन्थालयः ग्रन्थः। ग्रन्थालये ग्रन्थः अस्ति। ग्रन्थः नीतिविषयाः। ग्रन्थे नीतिविषयाः सन्ति। अन्ये शब्दाः। पाठशाला, वाटिका, लता, शाखा, पिपीलिका। पाठशाला, वाटिका। पाठशालायां वाटिका अस्ति। वाटिका लता। वाटिकायां लता अस्ति। लता शाखा। लतायां शाखा अस्ति। शाखा पिपीलिका। शाखायां पिपीलिका अस्ति। अन्ये शब्दाः। नगरी, विपणिः, वीथि, प्रदर्शिनी, अधिकारिणी। नगरी विपणिः। नगर्यां विपणिः अस्ति। विपणिः वीथि। विपण्यां वीथि अस्ति। वीथि प्रदर्शिनी। वीथ्यां प्रदर्शिनी अस्ति। प्रदर्शिनी अधिकारिणी। प्रदर्शिन्याम् अधिकारिणी अस्ति। संस्कृताध्ययने मम महती आसक्तिः अस्ति इति वाक्ये आसक्तेः आधारः संस्कृताध्ययनं, किन्तु एषः अस्ति विषयरूपः आधारः। एतादृशस्य विषयरूपस्य आधारस्य अपि सप्तमीविभक्तिः भवति। एतद्विषये अभ्यासं कुर्मः। अभ्यासः। आवरणे दत्तानां शब्दानाम् उचितैः रूपैः रिक्तस्थलानि पूरयत। यथा, सः भवतः अनादरः मास्तु। तस्मिन् भवतः अनादरः मास्तु। अग्रे
संस्कृतं जनाः प्रीतिं प्रदर्शयन्ति संस्कृते जनाः प्रीतिं प्रदर्शयन्ति शरीरस्य अलङ्कारः मम अभिरुचिः नास्ति शरीरस्य अलङ्कारे मम अभिरुचिः नास्ति मधुरखाद्यम् एतावती प्रीतिः किमर्थम् मधुरखाद्ये एतावती प्रीतिः किमर्थम् देवः भक्तः कृपां प्रदर्शयति देवः भक्ते कृपां प्रदर्शयति चित्रलेखनं बालकस्य अतीव आसक्तिः चित्रलेखने बालकस्य अतीव आसक्तिः स्निह्यति विश्वसिति इत्येतयोः धात्वोः प्रयोगः यत्र भवति तत्र स्नेहस्य विश्वासस्य च यत् पात्रं तस्य सप्तमी विभक्तिः भवति उदाहरणं माता पुत्रे विशेषतः स्निह्यति अभ्यासः आवरणे दत्तानां शब्दानाम् उचितैः रूपैः रिक्तस्थलानि पूरयत सः वञ्चकः अतः सः मा विश्वसितु सः वञ्चकः अतः तस्मिन् मा विश्वसितु अग्रे ये जनाः स्नेहं प्रदर्शयन्ति ते जनाः स्निह्यन्ति ये जनेषु स्नेहं प्रदर्शयन्ति तेषु जनाः स्निह्यन्ति रावणः स्वशक्तिः अधिकं विश्वसितवान् रावणः स्वशक्त्याम् अधिकं विश्वसितवान् स्वशक्तौ इत्यपि भवति यानं विश्वस्य गतः अहं मूर्खः सञ्जातः याने विश्वस्य गतः अहं मूर्खः सञ्जातः भवतः वचनानि विश्वस्य अहम् अग्रे गतवान् भवतः वचनेषु विश्वस्य अहम् अग्रे गतवान् दशरथः पुत्राः अधिकं स्निह्यति स्म दशरथः पुत्रेषु अधिकं स्निह्यति स्म यः दुर्जनाः स्निह्यति सः अवश्यं हानिं प्राप्नोति यः दुर्जनेषु स्निह्यते सः अवश्यं हानिं प्राप्नोति राजनीतिजनाः भवन्तः कदापि मा विश्वसन्तु राजनीतिजनेषु भवन्तः कदापि मा विश्वसन्तु अन्यत्र कुत्र सप्तमी विभक्तिः भवति इति इदानीं जानीमः इन्द्रजित् मायासीतां केशेषु गृहीतवान् इत्येतस्मिन् वाक्ये ग्रहणक्रियायाः कर्म सीता कर्मभूतायाः सीतायाः अङ्गे केशे इन्द्रजित् गृहीतवान् एवं कर्मणः यस्मिन् अङ्गे ग्रहणं ताडनं प्रहरणम् इत्यादिकं भवति तस्य अङ्गस्य सप्तमी विभक्तिः भवति अभ्यासः अधः कर्तृपदं कर्मपदं कर्मणः अङ्गं क्रिया च क्रमेण निर्दिष्टानि सन्ति तेषां साहाय्येन पूर्णानि वाक्यानि रचयत यथा सः अहं वक्षस्थलं प्रहृतवान् सः मां वक्षस्थले प्रहृतवान् अग्रे आरक्षकः चोरः
कण्ठः गृहीतवान्। आरक्षकः चोरं कण्ठे गृहीतवान्। राक्षसी सीता केशाः गृहीतवती। राक्षसी सीतां केशेषु गृहीतवती। बालकः अन्यबालकः कपोलः ताडितवान्। बालकः अन्यबालकं कपोले ताडितवान्। माता पुत्रः प्रीत्या मस्तकं ताडितवती। माता पुत्रं प्रीत्या मस्तके ताडितवती। मल्लः अन्यमल्लः उदरं ताडितवान्। मल्लः अन्यमल्लम् उदरे ताडितवान्। योधः शत्रुः कण्ठः प्रहृतवान्। योधः शत्रुं कण्ठे प्रहृतवान्। एतं पदबन्धं सप्तमीविभक्तिरूपैः पूरयत। सचित्राः बालकथाः अस्यां पत्रिकायां भवन्ति। चन्दमामायां। पुष्पाणि कुत्र विकसन्ति? लतायां। धनम् अत्र स्थापयन्ति जनाः। धनस्यूते। अमूल्यानि लेखनानि अत्र सङ्गृह्णामि। सञ्चिकायां। वृक्षाः कदा पल्लविताः भवन्ति? चैत्रमासे। गुरुराघवेन्द्रः कुत्र वसति? मन्त्रालये। सः रात्रौ न खादति, तर्हि कदा? दिने। नागरिकाः अत्र वासं कुर्वन्ति। नगरे। दशावतारकथाः कुत्र सन्ति? पुराणेषु। राजा कुत्र विश्वसिति? सचिवेषु। अत्र मूल्याङ्कः लभ्यते। पत्रालये। प्राणाः एतेषु सन्ति। प्राणिषु। वार्ताः कासु मुद्रिताः भवन्ति? पत्रिकासु। जगतः प्रभौ भक्तस्य विश्वासः। विश्वेशे। अग्रिमः अभ्यासः एषः अस्ति। नारायणः कश्चन सरलः जनः। सः विविधेषु जनेषु विविधान् भावान् प्रदर्शयति। भावपात्राणि प्रथमादिक्रमेण संख्यया निर्दिष्टानि। तेषां सप्तम्यन्तरूपैः अधस्तनवाक्यानि पूरयत। उदाहरणं: नारायणः सः आदरं प्रदर्शयति। नारायणः तस्मिन् आदरं प्रदर्शयति। अनन्तरं नारायणः एषः प्रीतिं प्रदर्शयति। नारायणः एतस्मिन् प्रीतिं प्रदर्शयति। सा आसक्तिं। नारायणः तस्याम् आसक्तिं प्रदर्शयति। एषा विनयं। नारायणः एतस्यां विनयं प्रदर्शयति। भवान् वात्सल्यं। नारायणः भवति वात्सल्यं प्रदर्शयति। भवती मैत्रीं। नारायणः भवत्यां मैत्रीं प्रदर्शयति। अहं श्रद्धां। नारायणः मयि श्रद्धां प्रदर्शयति। ते स्नेहं। नारायणः तेषु स्नेहं प्रदर्शयति। एते नम्रतां। नारायणः एतेषु नम्रतां प्रदर्शयति। भवन्तः प्रेम। नारायणः भवत्सु प्रेम प्रदर्शयति। ताः गौरवं।
नारायणः तासु गौरवं प्रदर्शयति। भवत्यः विधेयताम्। नारायणः भवतीषु विधेयतां प्रदर्शयति। एताः भक्तिं। नारायणः एतासु भक्तिं प्रदर्शयति। वयं विशेषादरम्। नारायणः अस्मासु विशेषादरं प्रदर्शयति। इदानीं सप्तमी विभक्तिरूपाणि जानीमः। अधोनिर्दिष्टं कोष्टकं पठत। सप्तमी विभक्त्यन्तानि रूपाणि। इकारान्त पुल्लिङ्गशब्दः चेत् हरौ हरिषु। इकारान्त स्त्रीलिङ्गशब्दः चेत् एकवचने मत्यां मतौ इति रूपद्वयं भवति। मतिषु। इकारान्त नपुंसकलिङ्गशब्दः चेत् दद्नि ददिषु। इत्येवं रूपाणि भवन्ति। उकारान्त पुल्लिङ्गशब्दः चेत् गुरौ गुरुषु। उकारान्त स्त्रीलिङ्गशब्दः चेत् एकवचने धेन्वां धेनौ इति रूपद्वयं भवति। धेनुषु। उकारान्त नपुंसकलिङ्गशब्दः चेत् मधुनि मधुषु। इत्येवं रूपाणि भवन्ति। ऋकारान्त पुल्लिङ्गशब्दः चेत् पितरि पितृषु। ऋकारान्त स्त्रीलिङ्गशब्दः चेत् मातरि मातृषु। इत्येवं रूपाणि भवन्ति। ऋकारान्तः अन्यविधपुल्लिङ्गशब्दः चेत् कर्तरि कर्तृषु। इत्येवं रूपाणि भवन्ति। अधोनिर्दिष्टानां सप्तमीविभक्तिरूपाणि लिखत। उदाहरणं प्रवृत्तिः प्रवृत्तौ प्रवृत्तिषु। नाभिः नाभौ नाभिषु। भीरुः भीरौ भीरुषु। रज्जुः रज्जौ रज्जुषु। सन्ततिः सन्ततौ सन्ततिषु। माता मातरि मातृषु। श्रोता श्रोतरि श्रोतृषु। कार्यकर्ता कार्यकर्तरि कार्यकर्तृषु। गुणाणुः गुणाणौ गुणाणुषु। वायुः वायौ वायुषु। संस्कृतिः संस्कृतौ संस्कृतिषु। अग्रिमः अभ्यासः। आवरणे दत्तानां शब्दानां सप्तम्यन्तेन रूपेण रिक्तस्थलं पूरयत। अत्र एकवचनान्तानि रूपाणि एव अभिप्रेतानि सन्ति। उदाहरणं भक्तस्य साधुः विश्वासः आसीत्। भक्तस्य साधौ विश्वासः आसीत्। लक्ष्मणस्य भ्राता अतीव आदरः आसीत्। लक्ष्मणस्य भ्रातरि अतीव आदरः आसीत्। शबर्याः दाशरथिः अतीव आदरः आसीत्। शबर्याः दाशरथौ अतीव आदरः आसीत्। श्रवणकुमारस्य पिता अतीव आदरः आसीत्। श्रवणकुमारस्य पितरि अतीव आदरः आसीत्। भीष्मस्य माता अतीव आदरः आसीत्। भीष्मस्य मातरि अतीव आदरः आसीत्। एकलव्यस्य गुरुः अतीव आदरः आसीत्। एकलव्यस्य गुरौ अतीव आदरः आसीत्। जनकस्य दुहिता अतीव प्रीतिः आसीत्। जनकस्य दुहितरि अतीव प्रीतिः आसीत्। विवेकानन्दस्य भारतीयसंस्कृतिः अतीव प्रीतिः आसीत्। विवेकानन्दस्य भारतीयसंस्कृतौ अतीव प्रीतिः आसीत्। दिलीपस्य धेनुः
अतीव प्रीतिः आसीत्। दिलीपस्य धेनौ अतीव प्रीतिः आसीत्। अग्रिमः अभ्यासः। आवरणे दत्तानां शब्दानां सप्तमी बहुवचनान्तेन रूपेण रिक्तस्थलानि पूरयत। उदाहरणं हिन्दु ऐक्यं भवेत्, हिन्दुषु ऐक्यं भवेत्। अग्रे शिशु मुग्धता भवेत्, शिशुषु मुग्धता भवेत्। मुनि इन्द्रियनिग्रहः भवेत्, मुनिषु इन्द्रियनिग्रहः भवेत्। भ्रातृ सहमतः भवेत्, भ्रातृषु सहमतः भवेत्। नेतृ दूरदृष्टिः भवेत्, नेतृषु दूरदृष्टिः भवेत्। स्नायु शक्तिः भवेत्, स्नायुषु शक्तिः भवेत्। दधि रुचिः भवेत्, दधिषु रुचिः भवेत्। विपणि स्वच्छता भवेत्, विपणिषु स्वच्छता भवेत्। यातृ स्नेहः भवेत्। यातृषु स्नेहः भवेत्। मित्राणि, एवं वयं सप्तविभक्तीनामपि अभ्यासं कृतवन्तः। नमो नमः।